हर आरंभ का मैं अंत हूँ, हर अंत का मैं आरंभ हूँ। मैं सत्य हूँ, मैं शिव हूँ, मैं काल हूँ, मैं ही महाकाल। भक्तों, ऐसा कौन है जो दुनिया का सबसे अमीर व्यक्ति नहीं बनना चाहता? हर किसी की ख्वाहिश होती है कि उसके पास भी लंबी गाड़ी हो, बैंक बैलेंस हो। कुछ लोग पैसे से अमीर होते हैं और कुछ शिव के आशीर्वाद से। पैसे वाले के पास बैंक बैलेंस होता है, लेकिन शिव वाले के पास ब्रह्मांड की शक्ति होती है। अगर आप उन लोगों में से हैं जो दिन और रात मेहनत तो करते हैं, लेकिन आज तक एक दो पहिया की गाड़ी भी नहीं खरीद पाए हैं, तो आज मैं आपको एक ऐसा उपाय देने जा रहा हूं जो ना सिर्फ आपकी गरीबी मिटाएगा, बल्कि आपके घर में स्थायी रूप से मां लक्ष्मी का वास भी कराएगा। एक ऐसा धन प्राप्ति मंत्र जो स्वयं भगवान शिव ने अपने सबसे प्रिय भक्त को दिया था। यह वह शक्ति है जो मृत्यु को भी जीवन दे सकती है और दरिद्रता को दौलत में बदल सकती है। काशी नगरी में एक दरिद्र ब्राह्मण था। उसका नाम था भूदेव। वह रोज मंदिर जाता, पूजा करता, लेकिन घर में एक दाना तक नहीं होता था। एक रात वह तंग आकर रोते हुए शिवजी के मंदिर में गिर पड़ा और बोला, हे भोलेनाथ, मैं मर जाऊं इससे पहले मेरी गरीबी मर जाए। तभी मंदिर में तेज रोशनी हुई और एक दिव्य साधु प्रकट हुए। वो बोले, यदि तू वास्तव में कष्ट से मुक्त होना चाहता है तो 21 दिनों तक सूर्योदय से पहले इस धन प्राप्ति मंत्र का जाप कर और फिर देख धन की वर्षा कैसे होती है। भूदेव ने वैसे ही किया। 21 दिन बाद उसकी झोपड़ी एक व्यापारी की हवेली बन गई, जिसे उसने सस्ते में खरीद लिया और उस व्यापारी ने भी उसी दिन से अमीर बनने का कारण बताया। आप सोच रहे होंगे, यह धन प्राप्ति मंत्र इतना चमत्कारी कैसे हो सकता है? तो जान लीजिए, भगवान शिव का अघोर रूप वह रूप है जो अंधकार में भी प्रकाश लाता है, मृत्यु में भी जीवन देखता है और दरिद्रता में भी समृद्धि की ऊर्जा भर देता है। यह मंत्र इतना तीव्र गति से अपना प्रभाव दिखाता है कि आप रातों रात अंबानी जैसे दुनिया के सबसे अधिक धनवान व्यक्ति बन जाएंगे। लेकिन यह अपना प्रभाव तभी दिखाता है जब आप इसका पूरे 108 बार के लिए स्मरण करें या पूरे 108 बार के लिए सुने। अगर आप इसे आधा अधूरा सुनते हैं तो फिर आपको इसका कोई लाभ नहीं मिलेगा और यही गलती करते हैं सभी। अब आप सोच रहे होंगे, इस मंत्र का सही तरीका क्या है? तो मैं आपको इस वीडियो में यही बताने वाली हूं कि इस मंत्र को कैसे जपें, कब जपें और किस दिशा में बैठकर करें, ताकि धन की रुकावटें खुद ही रास्ता छोड़ दें। इसलिए वीडियो को अभी लाइक कर दीजिए, चैनल को सब्सक्राइब जरूर करें और कमेंट में AUM अघोराय नमः लिखकर शिवजी को प्रणाम करें, क्योंकि जब आप इस मंत्र का नाम लेते हैं तो शिव स्वयं आपको अपने अघोर रूप में आशीर्वाद देते हैं। अगर आप किसी कारणवश इस मंत्र का जाप नहीं कर सकते हैं तो आप अपने मोबाइल फोन पर भी चलाकर सुन सकते हैं, क्योंकि यह मंत्र बहुत ही तीव्र गति से अपना प्रभाव दिखाता है। भक्तों, एक बार कमेंट में हर हर महादेव लिखकर भोलेनाथ के चरणों में अपनी हाजिरी लगा दे, क्योंकि एक बार हाजिरी लगा दी तो समझो आपका काम तुरंत हो जाएगा। तो चलिए मंत्र की शुरुआत करते हैं। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता। ॐ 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। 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 उर्वारुकमिव। मृत्योर्मोक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् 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 मृत्योर्मोक्षीयमामृता। ॐ। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता। ॐ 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृता।